सभी को नमस्कार। अभी सभी अपना माइक म्यूट कर लेंगे। सभी को नमस्कार। पूर्व कक्षाओं की भांति आदि 1 मिनट। पूर्व कक्षाओं की भांति आज पुनः हम लोग एक नए विषय के साथ आज प्रशिक्षण हेतु उपस्थित हैं और आज हमारे समक्ष इस आवासीय पटल पर विद्यमान हैं आचार्य प्रदीप वर्मा जी। आप तिरुवनंतपुरम में अध्यापनरत हैं। प्रोफेसर प्रदीप वर्मा जी आज दैनंदिन व्यवहारेषु व्याकरणस्य सदुपयोगिता इस विषय पर अपना प्रशिक्षण यहाँ पर देंगे और बताएंगे जो कि इस विषय से संबद्ध मूक्स के पाठ्यक्रम की क्या दशा एवं दिशा है और किस तरह से ऐसे विषयों को लेकर के पाठ्यक्रम बनाया जा सकता है। चूंकि यह व्यावहारिक धरातल पर व्याकरण की उपादेयता को पाने के लिए प्रस्तुत हैं, तो अनिवार्य रूप से आप सभी के लिए ये रुचिकर होगा। महोदय निवेदनं भवति यत् यदि संभवति निश्चित भाषा रूपे प्रस्तुतिः भवेत्। तो हि अत्र सर्वे तो सामान्यतया संस्कृतज्ञाः एव सन्ति, किन्तु केचन एतादृशाः अपि सन्ति ये संस्कृतज्ञाः न सन्ति इति धिया निश्चित भाषायां भवति चेत् सर्वेषां कृते लाभाय भविष्यति। तो आदौ भवतां सर्वेषाम् अत्र स्वागतम्। विशिष्य अद्यतनीयः ये अतिथयः सन्ति तेषाम् अत्र अद्य स्वागतम् अस्ति। तर्हि साक्षात् कालातिक्रमणं न भवेत् इति धिया एव डॉक्टर प्रोफेसर प्रदीप वर्मा महाभागान् समनुबन्धे ते स्वकीयं प्रशिक्षणं अत्र उपस्थापयतु, येन सुजनाः अत्र लाभान्विताः भवेयुः इति एव सम्। अस्तु, धन्यवादः। श्रीगुरोश्चरणाम्भोजं यस्यां दिशि विराजते तस्यै दिशे नमस्कुर्मः कायेन वचसा धिया। नमो नमः श्रीगुरुपादुकाभ्यां राधारासेश्वरी रासवासिनी रसिकेश्वरी कृष्णप्राणाधिका कृष्णप्रिया च कृष्णरूपिणी कृष्णवामाङ्गसम्भूता परमानन्दरूपिणी कृष्णा वृन्दावनी वृन्दावन विनोदिनी चन्द्रावती चन्द्रकान्ता शरच्चन्द्रनिभानना। ओं श्री राधिकायै नमः। सर्वेभ्यो नमो नमः। दैनन्दिन व्यवहारेषु संस्कृतव्याकरणस्य सदुपयोगिता विषयक मूक्स् पाठ्यक्रमनिर्माणम् इति भवति विषयः। तत्र केचन अंशाः अत्र उपस्थाप्यन्ते। पाठ्यक्रमनिर्माणं कथं भवेत् अथवा पाठ्यक्रमनिर्माणप्रसङ्गे के अंशाः आवश्यकाः, कति कालांशाः भवेयुः इत्येवमादीनि कार्याणि अत्र उपस्थाप्यन्ते। तत्र इदानीं पश्यन्ति वा? आम् अस्ति। अस्तु अस्तु। इदानीं तत्र अहम् एकैकं गत्वा किञ्चित् वदामि। तत्र
एवं वर्तते, यदि संस्कृतं सामान्यानां जनानां दैनन्दिनजीवनात् पृथक्क्रियेत तर्हि तेषां जीवनस्य प्रकाश एव विलुप्तः स्यात् इति। नाम संस्कृतं सदा सामान्यानां जनानां दैनन्दिनजीवने भवेत् इति अस्माकम् आशा। अतः तत्र ये विशिष्टाः गुणाः भारतीयसंस्कृतिं विश्वचिन्तने प्रतिष्ठापितवन्तः तेषाम् उपरि दुष्प्रभावः भवेत्, येन भारतस्य विश्वस्य च महती क्षतिः स्यात् इति काचन उक्तिः वर्तते सर मिर्जा इस्माइल इत्यस्य। अतः संस्कृतस्य प्राधान्यम् अस्माकं वयं जानीमः, संस्कृतस्य महिमावर्णनेन किमपि प्रयोजनं नास्ति अधुना। संस्कृतं सामान्यजनानां दैनन्दिनजीवने भवेत् इति अस्माकम् आशा। अतः संस्कृतस्य प्रसारार्थं किं किं करणीयम्? इदानीं संस्कृतं नाम किमिति चेत् संस्कृत इस् अ पवर्फुल् टूल् फॉर इन्फर्मेशन, inspiration, transformation and formation. What is transformation? Transformation means human being to being human. एवञ्च दयादिवत् गुणविशिष्ट मनुष्यवत् जीवित्वेन परिवर्तनम् अत्र उद्दिष्टम्। अतः संस्कृतभाषायाः विषये एवं चिन्ता वर्तते, अस्माकं संस्कृतेः वाहिका भवति। अत्र भारते अद्यापि यदा संस्कृतेः प्रस्तावः भवति तदा ऐदं प्राथम्येन संस्कृतस्य नाम उपादीयते। वयं जानीमः अस्माकं शिक्षणस्य मुख्यम् उद्देश्यं किमिति प्रथमं चिन्तनीयम्। मूक्स् पाठ्यद्वारा भवतु, अस्माकं शिक्षणस्य मुख्यम् उद्देश्यं संस्कृतेः दानं भवतु। नाम संस्कृतेः दानम् इत्युक्ते आशयविनिमयः इति वयं वदामः, परन्तु आशयः नाम कः? आशयते चित्तभूमौ इति आशयः। आशयः नाम संस्कार विशेषः इत्यर्थः। अतः आशयविनिमयः इत्युक्ते संस्कृतेः विनिमयः अपि भवति। अतः संस्कृतक्षेत्रे अथवा शिक्षणक्षेत्रे संस्कृतस्य स्थानम् अतिविशिष्टं वर्तते। तत्र व्याकरण अध्ययनेन किं प्रयोजनम् इति चेत् व्याकरणाध्ययनं व्यवहारकौशलं संवर्धयति इति तत्र व्याकरणस्य प्राधान्यम् इति वयं चिन्तयामः। तत्र दैनन्दिनव्यवहारः नाम पूर्वं कथमासीत् इदानीं कथमस्ति इति वयं चिन्तयामः। पूर्वं सर्वत्र संस्कृतशास्त्राणाम् अध्ययनाध्यापनविधिः संस्कृतभाषामुखेन एव आसीत्। तथा शास्त्रकाव्यादि विषयाणां सम्प्रेषणविधिः च सरलया संस्कृतभाषया आसीत्। शास्त्रमपि सरलया संस्कृतभाषया अत्र आसीत्। तदा संस्कृतभाषा व्यवहारभाषारूपेण आसीत् इत्यत्र भाष्यकाराः प्रमाणं महाभाष्ये बहूनि उदाहरणानि वर्तन्ते। तदा पाणिनेः लकारार्थप्रकरणं तत्र उदाहरणं भवति, आत्मनेपदप्रकरणं तत्र उदाहरणं भवति, परस्मैपदप्रकरणं तत्र उदाहरणं भवति। एवं संस्कृतं पूर्वम् अस्माकं व्यवहारे आसीत् इति। परन्तु अधुना का स्थितिः इति पश्यामः। इयं भाषा अन्य प्रान्तीयभाषा इव
आधुनिकयुगं प्रविष्टवती अधुना, परन्तु अधुनापि संस्कृतभाषा कथं प्रचलति, इतरभाषामुखेनैव प्रचलति। संस्कृतभाषा इतरभाषामुखेन प्रचलति इति अस्माकं दोषः। अतः पूर्णा भाषा अथवा समर्था इयं भाषा अन्यभाषामाध्यमम् आश्रित्य अधुना विकला इव भवति। अतएव संस्कृतं संस्कृतेन इति अस्माकं चिन्ता। अधुना व्यवहाररूपेण संस्कृतं कुत्र वर्तते? केषुचित् स्थानेषु एव संस्कृतं वर्तते। दैनन्दिनव्यवहारः इत्युक्ते कथं भवति? यथा क्रीडाङ्गणेषु जनाः बालाः सम्भाषणं कुर्वन्ति, तथा कार्यालयेषु सम्भाषणं जनाः कुर्वन्ति, तथा आपणे कुर्वन्ति, तथा अन्यत्र अन्यत्र यदा संस्कृतेनैव सम्भाषणं भवति तदा एव व्यवहारः इति वक्तुं शक्यते। परन्तु अधुना सर्वत्र व्यवहाररूपेण संस्कृतं नास्ति। अतः सा पुनरपि व्यवहारपथे आनेतव्या इति अस्माकम् इच्छा। अतः दैनन्दिनव्यवहारः इत्युक्ते न केवलं सम्भाषणमिति स्वीकुर्मः वयं। कला वर्तते, संगीतं वर्तते, शास्त्रं वर्तते, दर्शनानि सन्ति, आचारानुष्ठानानि सन्ति। नाम दैनन्दिनव्यवहारः भवति। अतः केवलं भाषणम् इति वयं न स्वीकुर्मः। अनन्तरं तत्र अत्र सर्वत्र संस्कृतभाषायाः स्थानम् अद्वितीयं भवति। कला वा भवतु, संगीतं वा भवतु, सर्वत्र संस्कृतस्य प्राधान्यम् अद्वितीयं भवति। वयं भाषां जानीमः, परन्तु भाषायाः शुद्धता कथं भवति? भाषायाः शुद्धता व्याकरणज्ञानेनैव भवति। इदानीं महाभाष्ये रक्षार्थं वेदानाम् अध्येयं व्याकरणमिति वर्तते। तत्र वेदानां रक्षा भवति व्याकरणस्य प्रयोजनमिति। परन्तु तत्र वयमेव चिन्तयामः, अत्र वेदशब्देन केवलं वेदः, ऋग्वेदः, यजुर्वेदः इत्येवं वा? महाभाष्ये तथा वर्तते। तथापि विधिज्ञाने इति धातोः उत्पन्नः शब्दः भवति वेदः। अतः यद् ज्ञानं वर्तते तस्य ज्ञानस्य रक्षणं व्याकरणज्ञानेन भवति इति वक्तुं शक्नुमः। एवञ्च वेदानां रक्षणं भवति, ज्ञानानां रक्षणं च व्याकरणज्ञानेनैव भवति इति वक्तुं वयं पारयामः। अतः व्याकरणं ज्ञानोद्घाटनस्य कुञ्चिकारूपेण भवति। तालः अस्ति, परन्तु तालस्य उद्घाटनं कथं भवति? कुञ्चिकया भवति। एवं कुञ्चिका भवति व्याकरणम् इति चिन्तयामः। अत एव तत्त्वावबोधशब्दानां नास्ति व्याकरणादृते इत्युक्तम्। शब्दानां तत्त्वावबोधः कथं भवति? एकस्य शब्दस्य ज्ञानम्, अतएव एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः इत्युक्तिः। अतः व्याकरणस्य प्राधान्यं सर्वत्र वर्तते। व्यवहारकौशलं तु प्रधानतया भाषणेन भवति। इदानीं संस्कृतं मम इति कथयतां संख्या अत्यल्पा एव। वयं जानीमः, भवन्तः विजानन्ति, संस्कृतं मम इति वदतां संख्या अत्यल्पा भवति। अतः किं करणीयं? सरल
संस्कृत द्वारा अथवा सरल संस्कृत प्रचार द्वारा यदि वयं महता प्रमाणेन सामान्यान् जनान् शिक्षयेमः तर्हि ममत्वं वहतां संख्या अपारा स्यात्। संस्कृतं मम इति वदतां संख्या अपारा स्यात्। अतः तर्हि एव बहुषु क्षेत्रेषु आनुकूल्यं च सिद्ध्येत्। कार्यालयः भवतु अन्यत्र वा भवतु, अन्यत्र भवतु, संस्कृतं मम इति वदतां संख्या अपारा भवेत् इति वयं चिन्तयामः। अतः संस्कृतस्य प्रसारणं करणीयं। तद्वारा संस्कृतं कथं पाठयामः? शुद्धसंस्कृतस्य पाठनं भवतु। तर्हि शुद्धसंस्कृतं नाम किं? पूर्वमुक्तं सरलं मानकं च संस्कृतम् इत्युक्तम्। अतः शक्तिग्रहम् इत्युक्तं। शक्तिग्रहं व्याकरणोपमानको शाप्तवाक्याद् व्यवहारतश्च इत्यनेन व्याकरणस्य प्रथमोपन्यासः भवति। अतः कला वा भवतु संगीतं वा भवतु, तत्र उक्तम् आधाररूपेण कश्चन ग्रन्थः वर्तते। तत्र ग्रन्थस्य विश्लेषणं कथं? व्याकरणद्वारा भवति। अतः संगीतं वयं पठामः, संगीतग्रन्थान् पठामः, संगीतग्रन्थानां विश्लेषणं कथं भवति? व्याकरणद्वारा भवति। कलाः पठामः वयं, तत्र कश्चन ग्रन्थः वर्तते, इदानीं नाट्यशास्त्रं वा भवतु, नाट्यशास्त्रस्य विश्लेषणं कथं भवति? व्याकरणद्वारा भवति। एवं सर्वत्र व्याकरणम् आवश्यकम्। अनेन संगीतछात्रः शब्दज्ञानम् अनुभूय अथवा शब्दान् जानन्ति, शब्दान् ज्ञात्वा ते व्यवहरन्ति। अथवा कलाः ये पठन्ति ते नाट्यशास्त्रं पठन्ति, नाट्यशास्त्रस्य विश्लेषणं व्याकरणद्वारा भवति। नाट्यशास्त्रं सम्यक् ज्ञात्वा ते व्यवहरन्ति। एवं न केवलं सम्भाषणेन अपितु शास्त्राध्ययनेन अथवा दर्शनाध्ययनेन, कलायाः संगीतस्य वा अध्ययनेन वा भवतु, सर्वत्र अस्य व्याकरणस्य महत्त्वम् अद्वितीयं वर्तते। अतः भाषायाः सम्यक् ज्ञानार्थं व्याकरणम् आवश्यकं। कथं दातुं शक्यते इति प्रश्नः। अधुना संस्कृतक्षेत्रे अस्माकं पाठनं कथं वर्तते इति वयं प्रथमं चिन्तनीयम्, अस्माभिः चिन्तनीयं वर्तते। संस्कृतक्षेत्रे काव्यद्वारा तथा कथाद्वारा, सुभाषितद्वारा, नाटकद्वारा, स्वस्थवृत्तपाठनद्वारा, नाम आयुर्वेदशास्त्रे एवं सरलसंस्कृतपाठनद्वारा दैनन्दिनजीवने व्याकरणस्य सदुपयोगिता कार्या इति वयम् इदानीं चिन्तयामः। तत्र एव अस्माकं मूक्स् पाठ्यक्रमनिर्माणं, नाम भाषायाः प्रथमस्तरे सरलं संस्कृतम् उपयुज्य अभिव्यक्तिकौशलं सम्पादनीयम्। परन्तु सरलीकरणम् इति वा, सरलीकरणं नाम तत्र चिप्रत्ययः वर्तते। पूर्वं सरलं न आसीत्, इदानीं सरलीकृतम् इति न। अतः सरलं संस्कृतम् इति करणं, न तु सरलीकरणम्। सरलीकरणेन संस्कृतस्य विकृतता सम्भवति। तथा अन्यभाषापदानि योजयित्वा संस्कृतं वदामः तर्हि
तत्रापि दोषः भवति। संस्कृतस्य मूलस्वरूपमेव नश्येत्। अतः सरलं संस्कृतं भवतु, मानकं संस्कृतं भवतु पाठ्यक्रमनिर्माणे। मानकसंस्कृतं नाम किमिति चेत् पाणिनीयपद्धत्या सम्मतमेव संस्कृतम्, पाणिनीयपद्धत्यनुसारं भवतु इति अस्ति। तथा पाठ्यक्रमनिर्माणे एवं चिन्ता कार्या यथाशक्ति अखिल भारतीय स्तरे सर्वत्र समानायाः अवगमन योग्यतायाः पालकं भवतु इति। नाम भारते सर्वत्र विद्यमानः शब्दः भवतु पाठनसमये इति चिन्ता कार्या अस्ति। एवं मनसि विचिन्त्य अग्रे गच्छामः। अतः भाषायाः सरलतायाः आवश्यकता किमर्थम् इति चेत् तत्र मुख्यं प्रयोजनं लोकव्यवहारः, तथा शिक्षणे माध्यमं, गौणं प्रयोजनं तु प्रसारः, पाठ्यपुस्तकनिर्माणम् एवं भवति। इमां चिन्तां मनसि निधाय एव मूक्स् पाठ्यक्रमः आयोजनीयः इति मम चिन्ता। अत्र पाठ्यक्रमनिर्माणं कथं भवेत्? इदानीं पाठ्यक्रमनिर्माणे का चिन्ता आवश्यकी इति मया अत्र उक्तम्। इदानीं पाठ्यक्रमनिर्माणे रीतिद्वयं वर्तते। एकं तु समग्रं विषयं विचिन्त्य पाठ्यक्रमनिर्माणं, नाम करिकुलम् इति वयं वदामः। अतः प्रथमं समग्रं विषयं विचिन्त्य प्रथमं पाठ्यपद्धतिरूपरेखा कार्या अहं प्रदर्शयामि अनन्तरं। तत्र पाठ्यपद्धतिरूपरेखायाम् उद्देश्यानि कानि? नाम अत्र एवं पाठनं भविष्यति, अस्य पाठनस्य अथवा अध्ययनस्य अध्यापनस्य उद्देश्यानि कानि इति उद्देश्यानि। कति मासाः आवश्यकाः? पाठ्यक्रमस्य पूरणाय, अध्यापनस्य पूरणाय कति मासाः आवश्यकाः? कति कालांशाः आवश्यकाः? कालांशाः नाम अवर्स्। भाषा कथं भवेत्? लैंग्वेज। अत्र के व्याकरणांशाः पाठनीयाः? कथं पाठनीयाः? अनन्तरं निर्दिष्टाभ्यासः, प्रश्नोत्तरं, परीक्षा च कथं भवेत्, एवमेव चिन्ता। अतः एकम् उदाहरणमहं प्रदर्शयामि। तत्र उदाहरणार्थम् अहं सुभाषितं स्वीकरोमि। इदानीं दैनन्दिनव्यवहारेषु संस्कृतव्याकरणस्य सदुपयोगिता विषय मूक्स् पाठ्यक्रमनिर्माणमित्यत्र अहं सुभाषितम् इति विषयं स्वीकरोमि। नाम किमर्थम् अयं विषयः इति चेत् इदानीं तत्र मूक्स् प्लाट्फार्म् बहूनि सन्ति। तत्र संस्कृत फॉर बिगिनर इति विषयमधिकृत्य कोर्सेरा इति प्लाट्फार्म् मध्ये पाठनं वर्तते। तथा
इंट्रोडक्शन टू संस्कृत इति विषयमधिकृत्य एडेक्स मध्ये वर्तते। संस्कृत लैंग्वेज एंड लिटरेचर इति विषयमधिकृत्य युडासिटी इत्यत्र इति प्लाट्फॉर्म मध्ये पाठनं प्रचलति। इंडियन फिलोसफी एंड संस्कृत इति विषये तत्र ओपन लर्न इति प्लाट्फॉर्म मध्ये पाठनं प्रचलति। संस्कृत एंड हिंदुइज्म इति विषयमधिकृत्य iTunes इत्यत्र पाठनं प्रचलति। iTunes U इत्यत्र पाठनं प्रचलति। एवं सर्वत्र संस्कृत विषये MOOCs द्वारा अध्यापनं प्रचलति। अतः भिन्नया रीत्या इदानीं काव्यद्वारा संस्कृत पठनं नाम व्याकरणाध्ययनम्। अनेन व्याकरणाध्ययनेन भाषायाः शुद्धता, अनन्तरं व्यवहारे शुद्ध संस्कृतस्य अथवा संस्कृतस्य प्रयोगः। एवं रीत्या सुभाषितानां स्वीकरणेन कथं भवति MOOCs पाठ्यक्रम निर्माणमिति। तत्र प्रथमं किं करणीयम् इत्युक्ते प्लाट्फॉर्म स्वीकरणीयं। नाम अत्र बहवः स्तराः सन्ति। कोर्सेरा इति प्लाट्फॉर्म अस्ति, एडेक्स इति अस्ति, युडासिटी, ओपन लर्न, iTunes U, यूट्यूब एजु, एवमेवं बहवः स्तराः सन्ति MOOCs मध्ये। अतः प्रथमं प्लाट्फॉर्म स्वीकरणीयम्। अतएव अत्र उक्तं चूस् प्लाट्फॉर्म फर्स्ट इति। तत्र ऑब्जेक्टिव किं भवति? प्रैक्टिकल संस्कृत ग्रामर तु सुभाषिता इत्यत्र ऑब्जेक्टिव्स कथं स्यात्? एकम् उदाहरणमेव दास्यामि, भवन्तः चिन्तयन्तु, अनन्तरं नूतनं किमपि अस्ति चेत् कृत्वा पाठ्यक्रम निर्माणं कुर्वन्तु इति प्रार्थयामि। तत्र enable learners to apply Sanskrit grammar in daily conversations। नाम संस्कृत सुभाषितं पठित्वा तत्र व्याकरण विश्लेषणं कृत्वा व्याकरणज्ञानं सम्पाद्य ते प्रतिदिनं संभाषणे अथवा व्यवहारे संस्कृतभाषायाः सरल संस्कृतं वा किमपि प्रयोगं कुर्वन्तु इति। अतः संस्कृत ग्रामर इन डेली कन्वर्सेशन्स् इति। अनन्तरं रैटिंग उद्देश्यं भवति, थिंकिंग उद्देश्यं भवति, अंडरस्टैंड एंड अप्रिशिएट सुभाषितास्, अप्लाइंग देयर विजडम टू डेली लाइफ। सुभाषितस्य प्राधान्यं किम्? सुभाषितस्य प्राधान्यं नाम सुभाषितस्य प्राधान्यं वयं सर्वे जानीमः। सुभाषितेषु मानवजीवनस्य व्यावहारिकं ज्ञानं वर्तते। सुभाषितं जीवनस्य पथप्रकाशकं भवति। अनेन जीवनं सुखमयं स्यात्। अतः मनुष्य जीवितस्य अथवा मानव जीवनस्य अमूल्य निधिः भवति सुभाषितम्। अतः सुभाषितद्वारा जनाः संस्कृतं पठन्तु, अनन्तरं भाषणं कुर्वन्तु, लिखन्तु इति अस्माकम् इच्छा। एतदेव अस्माकम् उद्देश्यं। सुभाषितेन यानि तत्त्वानि उक्तानि तानि स्वजीवने आचरणीयानि। एवम् अस्माकम् उद्देश्यम्। अनन्तरम् एकम् उदाहरणं सुभाषितद्वारा MOOCs पाठ्यक्रमः कीदृशः इति। प्रथमं तावत् प्लाट्फॉर्म, तत्र कोर्सेरा वा भवतु, प्लीज सेलेक्ट द प्लाट्फॉर्म फर्स्ट। कोर्सेरा, एडेक्स, युडासिटी, ओपन लर्न, iTunes U,
एवमेवं प्लाट्फॉर्म्स् सन्ति, अतः चूस् प्लाट्फॉर्म् फस्ट्। देन् ड्यूरेशन्, षण्मासाभ्यन्तरे छात्राः सुभाषितद्वारा व्याकरणं ज्ञातुं समर्थाः भवेयुः इति। अनन्तरं तत्र 24 सप्ताहाः 24 वीक्स्, तत्र पुनरपि चिन्तनं। प्रथमं लेवल 1 नाम फाउंडेशन कोर्स इति रीत्या, देन लेवल 2 एक्सप्लोरेशन, देन एडवांस स्टडी, एवं लेवल 1 लेवल 2 देन एडवांस स्टडी इति रीत्या अत्र विभागः कार्यः। 1 to 4, 5 to 12, then 13 to 24 weeks. Then what are the materials? For example, the language of Subhashitas. सुभाषितानां भाषा इति एकः ग्रन्थः वर्तते। सः ग्रन्थः भवति अस्माकं स्टडी मेटीरियल। देन् संस्कृत इंग्लिश डिक्शनरी, देन् ऑनलाइन रिसोर्सेस लाइक वीडियोस, ब्लॉग्स, पॉडकास्ट्स एक्सेट्रा। एवं अस्माकं तत्र मूक्स् पाठ्यक्रमनिर्माणे एते अंशाः मनसि निधायैव निर्माणं करणीयम्। प्रथमं तु उद्देश्यम्, अनन्तरं प्लाट्फार्म्, अनन्तरं कति मासाः, तदनन्तरं कति खण्डाः अथवा सप्ताह खण्डाः अधिकाः भवेयुः, अनन्तरं कथं भवेत्, सुभाषितकक्ष्या कथं भवेत् इति समग्रासूत्रणं प्रथमं करणीयम्। नाम करिकुलम् इति वयं वदामः। अनन्तरं टीचिंग मेथडोलॉजी कथं भवति, तत्र ऑनलाइन रिसोर्स इत्यतः बहवः गुणाः सन्ति खलु। नाम फ्लेक्सिबल स्केड्यूल् वर्तते, ग्लोबल एक्सेसिबिलिटी अत्र वर्तते, सेल्फ पेस्ड लर्निंग अत्र भवति, मूक्स् द्वारा यदि पाठनं भवति तर्हि, एवं डाइवर्स कोर्सेस अत्र भवति, टीचिंग मेथडोलॉजी अत्र भिन्नं भवति। अतः टीचिंग मेथडोलॉजी सुभाषितकक्ष्यायां कथं स्यात्। प्रथमं तु लेक्चर डिस्कशन्स, देन ऑडियो विजुअल एड्स, देन ग्रुप एक्सरसाइज एंड एक्टिविटीज, देन क्वेश्चंस एंड आंसर्स, encourage self study and practice, एवं टीचिंग मेथडोलॉजी। सुभाषितान पाठनम् इत्यत्र एते विषयाः अत्र नीतयः भवन्ति। अनन्तरम् अस्माकं टार्गेट किं भवति, टार्गेट ऑडियंस। कदाचित् संस्कृतं येन पठितवन्तः ते अत्र प्रविशन्ति, नाम ओपन प्लाट्फॉर्म अस्ति इत्यतः अत्र फॉर्मल एजुकेशन स्यात्, इन्फॉर्मल एजुकेशन स्यात्, अथवा नॉन फॉर्मल एजुकेशन अपि अत्र भवति। अतः संस्कृतं येन पठन्ति अथवा पठितवन्तः पूर्वं, ते चिन्तयन्ति अहं संस्कृतं पठितुम् इच्छामि इति कृत्वा अत्र आगच्छन्ति। अनन्तरं
स्टूडेंट्स ऑफ इंडियन लैंग्वेजेस एंड लिटरेचर ते अपि आगच्छन्ति। अहं संस्कृत संभाषणं कर्तुम् इच्छामि, तत्र सरल संस्कृतं मानक संस्कृतं च भवतु, मम भाषायां दोषः न भवेत्, शुद्धं संस्कृतं भवेत् इति ये इच्छन्ति ते अपि अत्र ऑडियन्स् रूपेण आगच्छन्ति। तथा ये इच्छन्ति सर्वे, नाम संस्कृत भाषां ये इच्छन्ति अथवा अस्माकं संस्कृति ज्ञानम्, अस्माकं संस्कृतिः का इति ज्ञातुं ये इच्छन्ति ते सर्वे अत्र अस्माकं टार्गेट् भवन्ति। अतः पुनरपि एकवारम् अहं सूचयामि। प्रथमं तु ऑब्जेक्टिव्स, अनन्तरं चूस् प्लाट्फार्म फर्स्ट, अनन्तरं ड्यूरेशन weeks, and then level 1 choose, then advanced study, and then study materials, and then teaching methodology. And then इदानीम् अध्यापनम् अथवा अध्ययनं समाप्तं। प्रतिदिनम् अत्र अध्ययनस्य समाप्तौ असैन्मेंट्स् दातव्यमस्ति। तद् कथमिति अहं प्रदर्शयामि एकम्। अनन्तरं टेस्ट् भवति, क्वेश्चन् एंड आन्सर्स् भवति, एवं असेस्मेंट कथं भवति इति। तत्र 40% क्वेश्चन् एंड आन्सर्, 30% असैन्मेंट्स्, 30% टेस्ट् एवं स्यात्। देन् सर्टिफिकेशन्। केचन जनाः संस्कृतं ज्ञातुम् इच्छन्ति, ते आगच्छन्ति, पठन्ति, गच्छन्ति। परन्तु केषाञ्चन जनानां मनसि एवम् अस्ति, अहं सुभाषितद्वारा संस्कृतम् अथवा व्याकरणं पठित्वा परीक्षां लिखामि इति चिन्तयति। तर्हि तेषां कृते परीक्षा करणीया अस्ति। इदानीं स्वयं प्लाट्फार्म् मध्ये एवं वर्तते खलु। तत्र ये परीक्षार्थम् इच्छन्ति ते परीक्षां लिखन्तु, ये न इच्छन्ति ते न लिखन्तु इति। अतः परीक्षा कार्या चेत् परीक्षा कार्या, तत्र सर्टिफिकेट् अपि दातव्यमस्ति। परन्तु सर्टिफिकेट् ऑफ कंप्लीशन अपॉन फिनिशिंग द कोर्स सक्सेसफुली अनन्तरमेव दद्यात्। एवं भवति अस्माकं करिकुलम फ्रेमिंग। देन् उदाहरणम्, एकम् उदाहरणम् अहं दास्यामि। इदानीम् आहत्य कक्षा कथं भवेत् इति वयं चिन्तितवन्तः। अनन्तरम् एकैकं कालांशं स्वीकृत्य लेसन् प्लान् इति रूपेण चिन्तनीयं वर्तते। आहत्य एवं भवति, तर्हि लेसन् प्लान् कथं स्यात्, सुभाषित एवं मूक्स् पाठ्यक्रम निर्माणे एवं निश्चयेन करणीयं। केवल लेसन् प्लान् न पर्याप्तम्। आहत्य करिकुलम् कथं भवेत्, अनन्तरं लेसन् प्लान्, एवं द्विधा कार्यम् अस्ति। लेसन् प्लान् कथं भवेत् इति तत्र उदाहरणं, तत्र किं वर्तते, पाठ्यक्रमे ये अंशाः निर्णीताः, इदानीम् एते अंशाः अत्र भविष्यन्ति इति पाठ्यक्रमे निर्णयः सञ्जातः। तत्र उद्देश्यं किमित्यपि वर्तते। एवं उद्देश्यानां स्वांशीकरणं यथा स्यात् अथवा निर्णीतानाम् अंशानां स्वांशीकरणं यथा स्यात् तथा पाठनबिन्दूनां निर्णयः कार्यः। प्रतिदिन पाठनबिन्दु नाम लेसन् प्लान् तत्र करणीयमस्ति। उदाहरणं पश्यतु, तत्र फौण्डेशन् कोर्स् एवं स्यात्। इदानीं भवन्तः परिवर्तनं कुर्वन्तु।
तथापि एकम् उदाहरणरूपेण अहं ददामि। तत्र प्रथमसप्ताहे introduction to Subhashitas, their significance and history. Then द्वितीये तृतीये च सप्ताहे basic Sanskrit grammar review. नाम अत्र वयं चिन्तितवन्तः कथं भवति व्याकरणविश्लेषणम् अत्र भवति। सुभाषितपठने व्याकरणविश्लेषणं च भवति। तत्र एते अंशाः पाठनीयाः, व्याकरणकार्याणि पाठनीयानि। तत्र सन्धि, समासः, विभक्ति अथवा कृदन्त, तद्धितान्त भवतु। तत्र के अंशाः पाठनीयाः इति समग्रसूत्रणे वर्तते। तदधिकृत्य लेसन प्लान् करणीयम्। अत्र कदाचित् सर्वं पाठयितुं वयं न शक्नुमः। संस्कृतव्याकरणं सम्पूर्णं पाठयामि अहम् इति नास्ति। यत् अवश्यम् आवश्यकं तस्य पाठनम् अत्र भवतु। नाम प्रथमं सूत्राणि नावश्यकानि, अनन्तरं कदाचित् जनाः इच्छन्ति अत्र किमपि प्रमाणमस्ति वा, अस्ति चेत् ते पृच्छन्ति। कदाचित् अत्र क्वेश्चन् आन्सर् मध्ये अथवा तेषां तैः सह कदाचित् वार्तालापं भवन्ति। तत्र यदा भवति तदा ते पृच्छन्ति अत्र प्रमाणमस्ति वा, अत्र सन्धिप्रकरणे पाणिनेः सूत्रमस्ति वा इति पृच्छन्ति चेत् वदन्तु। प्रथमं तु बेसिक् संस्कृत ग्रामर्, तत्र सन्धि एवं कृत् विभक्ति, तत्र विभक्तिज्ञानं निश्चयेन आवश्यकं भवति। नाम व्यवहारे अपि कारकज्ञानम् आवश्यकं भवति। यदा संस्कृतसम्भाषणं भवति तदा कारकस्य आवश्यकता वर्तते एव। अतः विभक्तिज्ञानं निश्चयेन आवश्यकं, सन्धिज्ञानम् आवश्यकं। आवश्यकं चेत् समयः अस्ति चेत् अथवा अस्माकं पाठ समग्रसूत्रणे एवं वर्तते। नाम संस्कृत ग्रामर् के अंशाः अत्र पाठनीयाः इति वयं चिन्तितवन्तः। तत्र तं विषयम् अत्र स्वीकरोतु। एवमेव सन्धि, कृत्, विभक्ति एवं तृतीय सप्ताहे अपि बेसिक् संस्कृत भवतु। कदाचित् परिवर्तनं चतुर्थे सप्ताहे अपि भवति, परन्तु अहम् अत्र तृतीय सप्ताहपर्यन्तं लिखितवान्। अनन्तरं स्टार्ट् वित् सिम्पल् सुभाषिता। सत्यं वद, धर्मं चर। तत्र सत्यं वद इति अस्ति। वयं पृच्छामः सत्यं वद इति अस्ति। पूर्वं तत्र द्वितीय तृतीय सप्ताहे तत्र विभक्तिपाठनावसरे क्रिया परिचयः भवति, कर्तुः परिचयः भवति, एवं कर्मसंज्ञायाः परिचयः भवति। एवम् अत्र सत्यं वद इति वयं वदामः। तदा तत्र पृच्छामः अत्र वद इत्यस्ति, अत्र कर्तृपदमस्ति वा इति। एवमेवं कक्षा चालनीया वर्तते। एवं स्टार्ट् वित् सिम्पल् सुभाषिता, धर्मं चर, एनलैस् द सुभाषिता स्ट्रक्चर and vocabulary and meaning. तत्र चतुर्थ सप्ताहे एवं भवेत्। अनन्तरं स्टडी ऑफ सुभाषित वर्च्यूस्, नाम अहिंसा, परमो धर्म इत्यादीनां चिन्तनम् अत्र वर्तते। देन् मोरालिटी, तत्र सुभाषितानि सन्ति चेत् योजयन्तु, पाठनं कुर्वन्तु। परन्तु तत्र लेसन् प्लान् कथं भवति, कथं भवेत् इति अत्र चिन्तयामि। अनन्तरं विस्डम् इति विषये, विद्या ददाति विनयं विनयाद्यादि पात्रताम् इति विषये अथवा कमपि विषयं स्वीकृत्य अत्र करोतु। देन् तत्र
9 to 12 explore Subhashita's own life lessons, spiritual growth, Tattvamasi, etc. Subhashitam अथवा तादृशं वाक्यं स्वीकृत्य वसुधैव कुटुम्बकम् इत्यादि वाक्यं स्वीकृत्य पाठनं भवतु। अनन्तरं advanced study means the commentaries and interpretations, historical context and cultural significance of Subhashita. तत्र व्याख्यानानि सन्ति, व्याख्यानानां परिचयः भवति, अनन्तरं तेषाम् आचरणविषये चिन्तनं भवति। एवं सर्वं पाठयित्वा अनन्तरं the language, Subhashita language and style. We are analyzing Subhashita language and style. कथं भवति language, अतः भाषा कथं वर्तते, अस्य शैली कथं वर्तते, अस्याः भाषायाः शैली विषये चिन्तनम्, एवं अनन्तरकालांशः। अनन्तरं apply Subhashita teachings on to relationship and decision making daily to day life इति एकं चिन्तनं वर्तते। एवं समग्रसूत्रणं भवति, लेसन प्लान् अपि भवति। तदा एकैकं सप्ताहं स्वीकृत्य लेसन प्लान् निर्माणं भवतु, नो चेत् अस्माकं पाठ समग्रसूत्रणे यद् वर्तते तद् न भवति। अतः तत्र एडवांस स्टडी कथं भवेत् अथवा तत्र लेवल 2 कथं स्यात्, लेवल 1 कथं स्यात् इति चिन्ता कार्या वर्तते। एकम् उदाहरणम् अहं दास्यामि। तत्र सुभाषिताध्ययनस्य प्रमुखलक्ष्यम् एवम् अमुं पाठ्यक्रमम् आधृत्य एकैकस्यापि सुभाषितस्य कालांशनिर्णयः कार्यः। अस्य कालांशस्य उद्देश्यं किम् इति निर्धार्य पाठ्यबिन्दूनां विश्लेषः करणीयः। एकं सुभाषितं स्वीकुर्मः, तत्र इम्पोर्टेण्ट् पायिण्ट्स् पाठ्यबिन्दवः, तेषां बिन्दूनां विश्लेषः कथम् इति चिन्तनम् आवश्यकम्। पश्यतु लेसन प्लान्। तत्र प्रथमं तु recite and write on the board Subhashita, introduce the Subhashita, 5 minutes. Eka khanda iti swikurmaha, 1 hour. 5 minutes, introduce the Subhashita, recite and write on the board. Then ask the students to repeat and practice pronunciation. Pronunciation अपि अत्र भवतु 5 निमेषाः। उदाहरणं तु अयं निजपरो वेति गणना लघुचेतसा मुदारचरितानां तु वसुधैव कुटुम्बकम् इति अस्ति। अत्र एवं वर्तते, इदानीं तत्र सङ्गीतरूपेण उक्त्वापि स्थापयितुं शक्यते मूक्स् मध्ये। केवलम् अस्माकं काव्यालापनम् अथवा सुभाषितालापनं न, सङ्गीतरूपेणापि कृत्वा मूक्स् मध्ये स्थापयितुं शक्यते। तत्र बहूनि उपकरणानि सन्ति। अनन्तरं वोकाबुलरी इति 10 minutes स्वीकुर्मः, break down the Subhashita into individual words, then explain meaning, usage and context. यथा पदच्छेदः इति, अयं निजः परः वा इति गणना लघुचेतसाम् उदारचरितानां तु वसुधा एव कुटुम्बकम् इति पदच्छेदः। अनन्तरं पदपरिचयः कथं भवति, तत्र कक्ष्यायां वयं कृत्वा दद्मः, अयम् इति कथं भवति, तत्र प्रातिपदिकं कथं भवति, निजः इति अकारान्तः भवति, निज इति प्रातिपदिकं पुल्लिङ्गः भवति। एवमेवं वयं तत्र
प्लाट्फार्म् मध्ये पाठयामः। छात्राः अनन्तरं शृण्वन्ति, पठन्ति, कदाचित् शङ्काः पृच्छन्ति, मूक्स् द्वारा एव ते तत्र शङ्काः लिखन्ति, वयं दृष्ट्वा शङ्कानिवारणं कुर्मः। एवम् अनन्तरम् अर्थावबोधः कथं भवति इति लघुचेतसां भवति। तत्र लघु लघु प्रश्नः का लघुचेतसां भवति, गणना लघुचेतसां भवति, कीदृशी गणना लघुचेतसां भवति, कुटुम्बकम्, एवमेवम् अर्थावबोधः इति वर्तते। तदनन्तरम् अन्वयः भवति। एवमेवं कुर्मः। मूक्स् प्लाट्फार्म् मध्ये एवं रीत्या वयं पाठयामः। अन्वयः भवति। अनन्तरं पदार्थः कथं भवति, पदार्थचिन्तनं पुनरपि अयम् एषः निजः आत्मीयः परः अपरः इत्येवं पदार्थविचारः आवश्यकः। अनन्तरं 20 निमेषः 20 minutes ग्रामर एक्सप्लेनेशन, explain rules and exceptions, case study, analyze the Subhashida's grammar structure. Then analysis 15 minutes, apply grammar rules to understand Subhashida meanings, group discussion, explore the Subhashida's significance. यथा अर्थकथनानन्तरं व्याकरणकार्य अयं निजः पाठनं कुर्मः। तत्र अयम् निजः इति स्थिते अत्र अयम् इति अनुस्वारः भवति। अत्र अनुस्वारसन्धिः वयं पाठयामः। एवं वेति वा इति स्थिते अत्र गुणसन्धिः भवति। नाम पूर्वं द्वितीयकालांशे तृतीयकालांशे च ये विषयाः पाठिताः ते अत्र भवेयुः, नाम नूतनं न भवेत्। अतः अस्माकं मनसि पूर्णं चित्रम् आवश्यकं। मम कक्ष्या एवं भविष्यति, मम आसूत्रणम् एवं वर्तते, अतः आसूत्रणानुसारं भवेत् कक्ष्या। अतः अत्र भाविनिकाले ये अंशाः भविष्यन्ति ते पूर्वमेव विचिन्त्य द्वितीये तृतीये कालांशे पाठयन्तु। तदधिकृत्यैव अत्र पाठनं भवति। नाम सन्धिकार्यं वयं पाठयामः अथवा समासकार्यं वयं एवम् अस्ति चेत् तत्र सन्धिकार्यविषये समासकार्यविषये तत्र पाठनं भवतु कालांशे। अत्र तत्र स्मारणमेव भवतु इति। एवम् उदारचरितानां तु वसुधैव वसुधाधिगमेव वसुधैव इति कृत्वा पुनः अभ्यासः करणीयः अथवा कारणीयः। अयम् एवमेवं वाक्यरचनाभ्यासः भवति, पदार्थानां योजनाभ्यासः च भवेत्। अनन्तरम् असैन्मेण्ट्स् कथं भवति, क्यूस् रूपेण भवति। अनन्तरं 1 point to each question कथं भवति, एकं प्रश्नं दद्मः, तत्र एकस्य प्रश्नस्य 1 point for each question। लास्ट डेट अपि भवतु, तत्र लास्ट डेट अत्र अस्य मासस्य दिने अस्मिन् दिने अस्य यन् भवति, एवं लास्ट डेट अपि दत्वा असैन्मेण्ट्स् ददातु। उदाहरणार्थं लघुचेतसाम् इत्यत्र प्रातिपदिकम् अस्ति। लघुचेतः, लघुचेतसः, लघुचेतस्, लघुचेतसा इत्येवं कृत्वा तत्र अंशानां नाम तत्र प्रातिपदिकं यद् वर्तते तत्र एकः अङ्गः, वसुधैव इत्यत्र सन्धिः, एवम् अव्ययपदम् अस्ति, वसुधा इत्यत्र अर्थः कः, एवं कृत्वा वयं पाठयामः चेत् छात्राः सुभाषितं जानन्ति,
सुभाषितस्य विश्लेषणद्वारा व्याकरणं जानन्ति, सुभाषिताध्ययनद्वारा जीवनं सुकरं भवति, व्याकरणाध्ययनद्वारा भाषायाः सौन्दर्यमपि वर्धते। अतः सुभाषितद्वारा संस्कृतव्याकरणस्य अध्ययनेन दैनन्दिनव्यवहारेषु संस्कृतस्य प्रयोगे तेषां शुद्धता भवति। यानी संस्कृतभाषायाः शुद्धं रूपं भवति, सुन्दरं रूपं वयं द्रष्टुं शक्नुमः। अतः संस्कृतं सर्वत्र प्रसारयामः। एवं काव्यद्वारा शक्यते, नाटकद्वारा शक्यते, परन्तु अत्र केवलं काव्यं पाठयित्वा स्तुत्तरस्य देवतात्मा एवं पाठयित्वा प्रयोजनं नास्ति। अत्र अस्ति उत्तरस्यां दिशि इति स्वीकृत्य व्याकरण विश्लेषणं कृत्वा यदि वयं पाठयामः तर्हि दैनन्दिनव्यवहारेषु अपि उपकाराय भवति। अतः एवं रीत्या एकं पाठ्यक्रमं भवन्तः कुर्वन्तु। मूक्स् पाठ्यक्रम सुभाषितं वयं पाठयामः मूक्स् द्वारा। अनन्तरम् अत्र भवताम् अवकाशः अस्ति, भवन्तः चिन्तयन्तु। अनन्तरं पुनः अपि के अंशाः योजनीयाः। एवमेवं भवति मूक्स् पाठ्यक्रमः। नाम समग्रासूत्रणं वर्तते, प्रतिदिनासूत्रणमपि वर्तते। एवं कृत्वा एव अग्रे गन्तव्यं, नो चेत् पराजयः भवति। कदाचित् व्याकरणचिन्ता एवं गच्छति, कदाचित् अन्यत्र गच्छति। अतः सर्वदा समग्रासूत्रणे श्रद्धा कार्या। तदनुकूलमेव दैनिकासूत्रणं भवेत् इत्येवमेव अहमत्र सूचयामि। अनन्तरम् अत्र कालांशः अस्ति वा, प्रश्नस्य वा किमपि? यदि किसी को कोई प्रश्न हो, कोई जिज्ञासा हो तो आप इसमें प्रश्न रख सकते हैं। आज जो एवमेव खलु भवतां चिन्तनम् एवं स्यादेव खलु महाशय मूक्स् पाठ्यक्रमविषये? अवश्यम अवश्यम महोदय। सत्यम्। अनम्यूट करके तो बोलेंगे जो भी अपना प्रश्न रखना चाह रहे हैं। संस्कृते तु वरं सम्यक् वक्तुं शक्यते, हिंदी भाषायाम् अधिकम् अहं समस्या नास्ति। यदि हिंदी भाषायामपि भवति तर्हि अनुवाद माध्यमेन उमा महेश्वरी महोदय किञ्चित् वक्तुकामः अस्ति। धन्यवादः महोदय, बहु सम्यक् आसीत् महोदय। व्याकरणदृष्ट्या सामान्य एकविषयं स्वीकृत्य कथं वयं मूक्स् कुर्मः इति प्रतिपादनं बहु उत्तमम् आसीत्। एतत् तु उत्तममार्गदर्शनं। वस्तुतः मूक् तु भवत्येव, टेक्नालजि भिन्नं, किन्तु पाठ्यक्रमः करणीयः इत्युक्ते क्रमशः एतादृश एक उदाहरणं स्वीकृत्य तत्र किं किं स्यात् इति लेसन् प्लान् इत्यादिकं सम्यक् विवरणं कृतवान् अस्ति महोदय। अत्र लेवल् 1 लेवल् 2 इति भिन्न भिन्न स्तरानुगुणं करणीयम् इति उक्तवान् किल महोदय। तत्र व्याकरणदृष्ट्या इदानीं सुभाषितं पाठयामः चेत् तत्र व्याकरणदृष्ट्या एतद् समासादिकम् अनन्तरं कारकविभक्त्यादिकम् इत्यादि वयं पश्यामः चेत् सन्धिः तु प्रथमस्तरे स्यात्। समास इत्यादिकं कस्मिन् स्तरे वयं कुर्मः, कथं कुर्मः, तस्य उपस्थापनादिकं कथं भवेत् इति किञ्चित् वदन्तु महोदय। इदानीं तत्र सन्धिविषये प्रथमं सन्धिविषये एव चिन्ता भवतु, चर्चा भवतु। अनन्तरं यदि वयं तत्र सुभाषितपाठनावसरे समासं पाठयामः तर्हि
समासविषये अनन्तरकालांशः भवतु। तत्र लघु लघु उदाहरणं दत्त्वा वयं पाठयामः। नाम इदानीं द्वन्द्वसमासे एकं स्वीकुर्मः, एवं लघु लघु उदाहरणद्वारा तत्र प्रदर्शनं कृत्वा पाठयामः चेत् वरम्। पुनः तत्र काव्यशास्त्रपरिचयः किमपि करणीयः चेदपि महोदय, कारणं तत्र अलङ्काराणाम् उपस्थापनं, पुनः तत्र काव्यसाहित्यदर्पणादिकं तस्य फौण्डेशन् किमपि अत्र किञ्चित् प्रकाशं कर्तुं शक्यते वा? एवं कर्तुं शक्यते चेत् कथं कर्तुं शक्यते सरलमुखेन? सुभाषितविषये तद् काव्यशास्त्रविषये भवतु इति मे मतिः। कारणं सुभाषितविषये अस्माकं चिन्ता एवं वर्तते, संस्कृत पठनं व्याकरण अध्ययनं तथा सुभाषित अध्ययनेन तेषां व्यवहारे किञ्चित् उन्नतिः। अतः यदि काव्यं पाठयामः तर्हि अलङ्कारशास्त्रपाठनं वयम् इच्छामः तर्हि अलङ्कारं पूर्वमेव किञ्चित् तत्र प्रथमस्तरे वा द्वितीयस्तरे वा अलङ्कारस्य तदपि तत्र के अलङ्काराः भवेयुः इति चिन्ता आवश्यकी। नो चेत् समग्रम् उपमा वा उत्प्रेक्षा वा रूपकं वा भवतु, तत्र अस्य उपस्थापनमेव भवेत्। नो चेत् अलङ्काराणां सर्वेषापि उपस्थापनेन भ्रमः भवति छात्राणाम्। अतः तत्र ते अनन्तरं पठन्तु। इदानीं अस्य काव्याध्ययनेन अथवा अनेन काव्याध्ययनेन वा अथवा सुभाषित अध्ययनेन वा ते इच्छन्ति पुनः अपि संस्कृतं किञ्चित् अध्ययनं करणीयमिति इच्छन्ति चेत् लघुसिद्धान्तकौमुदी वा अथवा कुवलयान्तं वा पाठयामः मूक्स् द्वारा। प्रथमं रुचिः उत्पादनीया अस्ति। उत्तमं महोदय, धन्यवादः। भवता तु अस्माकं कृते रुचिः उत्पादिता अस्ति। एक उत्तम मार्गदर्शनं महोदय, आउटस्टैंडिंग प्रेजेंटेशन महोदय, धन्यवादः। धन्यवादः। धन्यवाद महोदय। अन्ये अपि केचन सन्ति, किसी को और को कोई जिज्ञासा कोई प्रश्न है तो आप उपस्थापित कर सकते हैं, अन्यथा इस सत्र को यहीं पर अवसान की ओर ले जाएंगे, क्योंकि 5 बजे से पुनः अन्य कक्षा है। इस दृष्टि से किसी अन्य को कोई प्रश्न कोई जिज्ञासा तो अनम्यूट करके प्रश्न कर सकते हैं साक्षात। हमें लग रहा है कि प्रश्न नहीं है। यहाँ पर मैं उपस्थिति पत्रक ऐड कर रहा हूँ। आप सभी उपस्थिति पत्रक अनिवार्य रूप से सबमिट करेंगे ताकि वह उपादेय रहेगा सबके लिए। हेलो। हाँ सर, आप जुड़े हैं? हाँ, मेरा एक प्रश्न है। इतने बड़े विद्वान का उद्बोधन हम लोगों ने सुना, एक उत्कृष्ट, हम तो कह सकते हैं कि एक व्याख्यान था, और लग रहा था कि कोई संगीत की ध्वनि आ रही थी। मुझे ये भी लग रहा था कि मैं पूरी तरह से उसको समझ पाता तो कितना अच्छा होता, और शायद ये प्रेरित करता है कि संस्कृत भाषा को जितना जल्दी सीखा जाए, अधिक से अधिक समझा जाए, तो वो हमारे लिए काफी महत्वपूर्ण होगा। हम अपने विद्वान हमारे आज के जो वक्ता हैं उनसे मैं एक अनुरोध करूंगा। I will submit my request to him that is it possible to summarize your though it was a long and very elaborative lecture, so in nutshell can you summarize either in Hindi or in English, so that those with non-Sanskrit background may also understand the salient feature, though it is not possible, time is also very less, but that will help to
अंडरस्टैंड बेसिकली द आउटलाइन। मुझे बड़ा अच्छा लगेगा 1 या 2 मिनट में अगर संभव हो तो उसको, अगर उसके मूल बिंदुओं को अगर रेखांकित कर देंगे तो शायद हम सब लोगों के लिए काफी लाभप्रद होगा। Okay, sir, I will send it within 5 or 6 days within ओके in English. Okay. थैंक यू। अस्तु। तो इसी के साथ आज की यह जो सभा है इसको संपूर्ति की ओर ले जाते हुए हम सबसे पहले यहाँ पर समुपस्थित हमारे जो अतिथि हैं उनको हम अपने विश्वविद्यालय की ओर से, विभाग की ओर से धन्यवाद ज्ञापित करते हैं। इसके साथ ही साथ हमारे जो प्रशिक्षु यहाँ पर जुड़े हुए हैं उन सभी के प्रति हम आभार व्यक्त करते हैं कि आप तन्मयता से निरंतर युक्त होकर के सुनते रहे हैं। और इसके साथ ही साथ हम एक सूचना भी यहाँ पर प्रस्तुत करेंगे कि 26 तारीख को जो ये प्रस्तुति है उसके लिए 25 को अनिवार्य रूप से आप अपना पीपीटी संप्रेषित करें और पीपीटी निश्चित रूप से जो बताया गया है उन निर्देशों के अनुरूप होना चाहिए। और अंत में एक ऑब्जेक्टिव टेस्ट जो है वह निर्धारित है, जो जितने भी प्रशिक्षक आते हैं उन्हीं के द्वारा दिया गया लेक्चर के आधार पर रहेगा वह। तो उसमें भी आप लोगों को पार्टिसिपेट करें अनिवार्य रूप से। और अनुभव कथन के लिए अंतिम दिन का एक अवसर चयनित किया गया है जिसमें आप सभी जो भी अपना अनुभव साझा करना चाहते हैं तो 5-5 मिनट का अवसर दिया जाएगा। 5 लोगों का ही चयन किया जा सकता है अधिकतम। तो आप अपना नाम संप्रेषित कर सकते हैं हमें। और इसके साथ ही साथ अंतिम दिन अर्थात 5 तारीख को जिस दिन संपूर्ण समारोह हो रहा है उस दिन कतिपय महनीय व्यक्ति रहेंगे। उनके अध्यक्षता में, उनके मुख्यातिथित्व में यह कार्यक्रम की संपूर्ति होगी। और हम चाहेंगे कि उस दिन अनिवार्य रूप से सभी अपने वीडियो के साथ जुड़ेंगे, क्योंकि जिस समय में संपूर्ति कार्यक्रम होगा उस समय अनिवार्य रूप से आपका वीडियो ऑन रहे। यह हमारा नम्र निवेदन रहेगा, क्योंकि आप अगर ऐसे बंद करके जाते हैं तो ये अच्छा नहीं लगता है। क्योंकि उस दिन अंतिम रहेगा और बहुत ही धैर्य पूर्वक आप लोगों ने इतने दिनों से सुना, इतने दिनों से निरंतर रहे, ये हमारे लिए भी बहुत बड़ी बात है। और एक बार सभी अपना मुखाकृति का दर्शन करवाएंगे तो हम यहाँ पर स्क्रीनशॉट आप सबके लिए यहाँ पर हम शेयर कर पाएंगे, क्योंकि एक यादगार भी रहता है और उसके साथ साथ ये भी रहता है कि हाँ आप सजीव हैं ये सजीव अगर जिंदा है तो दिखना चाहिए, तो इस तरह है। तो हम एक बार स्क्रीनशॉट ले रहे हैं, तो जिनका हमें ये दिख रहा है उन्हीं के आधार पर। तो 1 मिनट मैं इसको अस्तु। तो इसी के साथ आज की सभा को हम यहीं पर संपूर्ण करते हैं। सभी को धन्यवाद, नमस्ते। धन्यवाद धन्यवाद। अस्तु, धन्यवादः। धन्यवादः महोदय, प्रणामः। हरि ओम्। धन्यवादः महोदय।
सभी इसको डिस्कनेक्ट कर दें लिंक को। अब कार्यक्रम समाप्त हो गया है। ये उपस्थिति पत्रक को मैं काफी देर से भरने की कोशिश कर रही हूँ, मेरा भी नहीं भरा जा रहा है सर। क्या समस्या आ रही है? पता नहीं, ये डायनेमिक लिंक नोट फाउंड इस तरह से करके कुछ दे रहा है।